दृश्यते वा? आम् अध्यापिका। अस्तु, गतकक्षायां सरला पुस्तके वयम् एकं श्लोकं पठितवन्तः। त्वमेव सर्वं मम देवदेव। का पठति? आद्या पठति। आम् अध्यापिका। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुः च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देवदेव। सम्यक्। बन्धुश्च द्रविणं। पलोमि पठति वा एकं श्लोकम्? त्वमेव माता च पिता त्वमेव, त्वमेव बन्धु च सखा त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्व मम देवदेव। बन्धुश्च द्रविणं। तनिषः पठति वा एकवारम्? आम्। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देवदेव। सम्यक्। अग्रे गच्छामः। प्रथमं पाठम् उद्घाटयामः। एषः मम ग्रन्थालयः। एतत् तत् एतस्य प्रयोगः वयं पश्यामः। ग्रन्थालयः जानाति वा? किम् अस्ति ग्रन्थालयः? लाइब्रेरी। एषः जानाति वा? एषः समीपे अस्ति चेत् एषः बालकः, एषः पुरुषः, एषः जनकः, एषः चषकः, एषः स्यूतः। समीपे तथा पुल्लिङ्गं सूचनार्थम् एषः एतत् तस्य एषः पुल्लिङ्गे रूपं स्वीकुर्मः। कथम्? एकं पाठं पठित्वा ज्ञास्यामः। पलोमि पठति वा? एषः ग्रन्थालयः। एषः सुन्दरः ग्रन्थालयः। एतस्य भवनं सुन्दरम् अस्ति। तत् भवनम् अतीव विशालम् अस्ति। तत् भवनं मार्गस्य पार्श्वे अस्ति। पृष्ठतः पार्श्वे। एतस्य नाम विवेकानन्द ग्रन्थालयः। एते छात्राः ग्रन्थालयं गच्छन्ति। एते बालकाः पुस्तकानि पठन्ति। सः पुस्तकं प्रत्यर्पयति। सः ग्रन्थालयात् गृहम् आगच्छति। एतौ छात्रौ द्वारे तिष्ठति। एतौ पुरुषौ सम्भाषणं कुरुतः। तिष्ठतः। सम्यक्। प्रत्यर्पयति। इदानीम् एषः एकवचने, एतौ द्विवचने, एषः एतौ एते बहुवचने, पुल्लिङ्गे प्रथमाविभक्त्यां रूपम् आगच्छति। अस्तु। शब्दार्थः अवन्तिका अस्ति वा कक्षायां? शब्दार्थः नाम पठतु। एषः वः दिस्। यः दिस्। हिंदी भाषायां यः। I did not see, sorry. ग्रन्थालयः। भाषा मास्तु, संस्कृतेन एव भाषणं करोतु। ग्रन्थालयः, पुस्तकालय, लाइब्रेरी, मम, मेरा, मै। एतस्य, इसका, ऑफ दिस। अतीव, बहुत, टू मच। तिष्ठतः, उह्रते, ठहरते हैं। स्टे। तो उपरि लिखितेषु वाक्येषु स्थूलाक्षरैः लिखितानि एषः, एतस्य, एते, सः, तत्, एतौ, ते इति पदानि सर्वनामपदानि सन्ति। तो वयं जानीमः नाउन् इति किं? नामपदानि। नाउन् जानाति वा? किमस्ति? किमस्ति? संज्ञा। संज्ञा। सम्यक्। तो ये शब्दाः संज्ञा शब्दानां तस्य किमस्ति? वयं संज्ञा शब्दानां स्थाने वयं प्रयोगं कुर्मः सर्वनामपदानां। सर्वनाम इति वदामः खलु? सर्वनामपदानि इति वदामः। इन् प्लेस् आफ् नाउन् यदि नामपदानाम् अन्यनामपदानां सूचनार्थं वयं प्रयोगं कुर्मः सर्वनामपदानि इति वदामः। जानाति खलु?
बालकः Pronoun. इदानीं नौन् संज्ञा पदानि जानाति वा संज्ञा दशसंज्ञा पदानि वदतु पावकी पावकी वदतु नामपदानि वदतु बालकः पुरुषः महिला विद्यालयः बालकः पुरुषः महिला हम्म, बालिका हम्म, छात्रा छात्रः माता पिता सम्यक् ग्रन्थालयः विद्यालयः कार्यालयः एतानि पदानि नामपदानि इदानीं सर्वनामपदानि विषये वयं पठितवन्तः अवन्तिका वदति वा सर्वनामपदानि कानि सर्वनाम इत्युक्ते बालकः बालिका न नामपदम् इत्युक्ते बालकः आम् नौन् संज्ञा अस्तु आम् अध्यापिका तो नामपदानां स्थाने यदि वयम् अन्यपदानां प्रयोगं कुर्मः तो सर्वनामपदानि इति वदामः एकं noun we use what pronouns hello this boy that girl आम् अध्यापिका this place अवगतम् आम् तो सर्वनामपदानि एषः एतस्य एते तत् सः एतत् सम्यक् इदानीम् अत्र एषः एतस्य एते एतौ इति पदानि एतत् यः इति शब्दस्य रूपाणि सन्ति सः तत् ते इति पदानि तत् वः इति शब्दस्य रूपाणि सन्ति एतत् तत् इतनयोः शब्दयोः रूपाणि त्रिषु लिङ्गेषु भवन्ति त्रिषु लिङ्गेषु इत्युक्ते लिङ्गत्रयं वयं पठितवन्तः न पुल्लिङ्गं स्त्रीलिङ्गं नपुंसकलिङ्गं त्रिषु लिङ्गेषु भिन्नरूपाणि सन्ति एषः यथा पुल्लिङ्गे सः पुल्लिङ्गे एषा सा स्त्रीलिङ्गे एतत् तत् नपुंसकलिङ्गे तत्र सर्वनामपदानां सप्तसु विभक्तिषु अपि रूपाणि भवन्ति कथं पश्यामः इदानीं पश्यतु त्रिषु लिङ्गेषु सप्तसु विभक्तिषु रूपाणि एतत् पुल्लिङ्गे इदानीं तनिषः पठति वा एतत् पुल्लिङ्गे रूपाणि त्रिषु वचनेषु सप्तसु विभक्तिषु आद्या पठतु एतौ अनिश एषः एतौ एते पुनः एषः एतौ एते एतत् स्त्रीलिङ्गे आद्या वदति वा रूपाणि एषा एते आम् अध्यापिका एषा एते एताः एताम् एते एताः एतया एताभ्याम् एताभिः एतस्य एताभ्याम् एताभिः एतस्यै एताभ्याम् एताभ्यः एतस्याः एताभ्याम् एताभ्यः एतस्याः एतयोः एतासाम् एतस्याम् एतयोः एतासु अवन्तिका वदतु एतत् नपुंसकलिङ्गे रूपाणि एतेन एताभ्याम् एतैः एतस्मै एताभ्याम् एताभ्याम् एतेभ्यः एतस्मात् एताभ्याम् एतेभ्यः एतस्य एतयोः एतेषाम् एतस्मिन् एतयोः एतेषु पावकी पठति वा तत् पुल्लिङ्गे रूपाणि सः तौ ते तं तौ तान् तेन ताभ्यं तैः तस्मै ताभ्यां तेभ्यः
तस्मात् ताभ्यं तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु सम्यक् इदानीं पलोमि पठिति वा तत् स्त्रीलिङ्गे तत् नपुंसकलिङ्गे रूपाणि सा ते ताः तां ते ताः तया ताभ्यां ताभिः तस्यै ताभ्यां ताभ्यः तस्याः ताभ्यां ताभ्यः तस्याः तयोः तस्मान् तस्यां तयोः तासु तत् ते तानि तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु सम्यक् इदानीम् अभ्यासं पश्यामः अधोलिखितानि वाक्यानि पठित्वा सर्वनामपदानि रेखाङ्कितानि कुरुत सः छात्रः अस्ति तौ वृषभौ स्तः ते युवकाः सन्ति सा शिक्षिका अस्ति आद्या पठतु वाक्यानि अध्यापिका ते बालके स्तः ते फले स्तः तौ पुरुषौ स्तः एते चटके कूजतः एते पुष्पे स्तः ताः छात्राः सन्ति तानि विमानानि सन्ति एते बालकाः क्रीडन्ति एताः छात्राः पठन्ति एतानि फलानि सन्ति तत् यानम् अस्ति एषः छात्रः अस्ति एषा महिला अस्ति एतत् पुष्पम् अस्ति सः शिक्षकः अस्ति सम्यक् इतरवचनरूपाणि लिखत तनिषः वदति वा सः तौ ते सः तौ ते तां ते ताः सम्यक् सम्यक् अग्रे एतत् एतौ एते एते एतानि आगच्छति नपुंसकलिङ्गे एषः आगच्छति एषः एतौ एते तत् ते तानि सम्यक् अग्रे एतेषां षष्ठी विभक्ति एतस्य एतयोः एतेषां सम्यक् अग्रे तस्य तयोः तेषां न इदानीम् एते अस्ति न वचने स्त्रीलिङ्गे किं भवति एतत् रूपम् एतत् एते एतानि एषा एते एताः स्त्रीलिङ्गे एतत् एते एतानि एतत् एते एतानि नपुंसकलिङ्गे भवति स्त्रीलिङ्गे एषा एते एताः अस्तु तस्य तत् शब्दस्य षष्ठी विभक्तं तस्य तयोः तेषां सम्यक् तानि तत्ते तानि सम्यक् इदानीं पलोमि गणे अनहरं पदं पृथक् कुरुत ऑड वन आउट सः तौ ताः किम् अस्ति सः तौ ते ताः सम्यक् नास्ति अग्रे तत् ते तानि ते तौ सम्यक् नास्ति तृतीयं वा तस्याः तस्य तयाः तस्याः तस्य समानं तया भिन्नं तृतीयविभक्त्यन्तं रूपम् अस्ति खलु अग्रे सः सा एतौ सः पुल्लिङ्गे एकवचनरूपम् अस्ति सा स्त्रीलिङ्गे अस्ति एतौ तो द्विवचने अस्ति खलु एकवचनरूपं नास्ति न तो एतौ सम्यक् नास्ति अत्र सः आगच्छति चेत् तत् आगच्छति
अग्रे एतत् एताः एते किं सम्यक् नास्ति? एतौ एताः एताः किमर्थम्? एतौ एतत् एते एतानि बहुवचनरूपम् आगच्छति खलु। एताः तु स्त्रीलिङ्ग् बहुवचनरूपम् अस्ति न, प्रथमविभक्तौ। तस्मिन् तयोः तासु तयोः तासु तस्मिन् तयोः तेषु आगच्छति न बहुवचने। एवमेव वयं किमस्ति विचारं कुर्मः, सम्यक् पदं किं नास्ति। अग्रे उदाहरणं दृष्ट्वा रिक्तस्थानपूर्तिं कुरुत। आद्या करोति वा? छात्रः आगच्छति तत्, तस्य रूपं किं सम्यक् भवति? अत्र छात्रः पुल्लिङ्गे अस्ति चेत् तो सर्वनामपदं सः रूपम् आगच्छति, सः छात्रः आगच्छति। अग्रे प्रयत्नं करोति वा? मयूरः नृत्यति, सः मयूरः नृत्यति। सम्यक्। अग्रे पुस्तकम् अस्ति, तत् पुस्तकम् अस्ति। एतत् अस्ति न, तो एतत् पुस्तकमेव सम्यक्। एतत् पुस्तकम् अस्ति। गायिका अस्ति, एतत् गायिका अस्ति। एतत् पुल्लिङ्गे अस्ति। एषा एषा गायिका। एषा गायिका अस्ति। शिक्षकः पाठयति, सः शिक्षकः पाठयति। एतत् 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 एतस्य सम्यक् रूपं वदतु। कृष्णा शयनं करोति। इदानीं पुनः चिन्तयतु। एषः शिक्षकः पाठयति, अवगतम्? आम्। अग्रे कृष्णा स्त्रीलिङ्गपदम् अस्ति, कृष्णा। तत् तस्य सम्यक् कृष्णा शयनं करोति। एषा कृष्णा। एतत् अस्ति चेत् एषा आगच्छति खलु, तत् अस्ति चेत् सा आगच्छति खलु। अग्रे सा कृष्णा शयनं करोति। फलानि पतन्ति। तत् फलानि पतन्ति। एतत् तस्य रूपं वदतु। इदानीं बहुवचनम् अस्ति न, बहुवचने अस्ति फलानि, फलम् एकवचने अस्ति, फलानि बहुवचने। एतत् फलं पतति, एते फले पततः, एतानि फलानि पतन्ति। सम्यक् अवगतम्? अग्रे पाचकाः पाकं कुर्वन्ति। पाचकाः पाकं कुर्वन्ति। पाचकः पाचकाः पुल्लिङ्गपदम् अस्ति खलु। आम्। तौ ते पाचकाः पाकं कुर्वन्ति। सम्यक्। इदानीम् अग्रे बालिकाः नृत्याभ्यासं कुर्वन्ति। एषाः बालिकाः एताः बालिकाः नृत्याभ्यासं कुर्वन्ति। सम्यक्। इदानीम् अवन्तिका वदति वा? दश आरभ्य उत्तराणि। छात्रौ भगवद्गीता पठतः। छात्रौ रामः रामौ रामाः, बालकः बालकौ बालकाः। तौ छात्रौ भगवद्गीता पठतः। सम्यक्। सः तौ बालकौ भगवद्गीतां पठतः। अग्रे भक्ताः देवालयं गच्छतः। तत् भक्तः एकवचने अस्ति, तस्य बहुवचनरूपं भक्ताः। सः बहुवचनरूपं ते भक्ताः देवालयं गच्छन्ति। सम्यक्। उत्तमानि फलानि सन्ति। उत्तमानि फलानि एतानि फलं फले फलानि। एतानि उत्तमानि फलानि सन्ति। सम्यक्। सुन्दराणि चित्राणि सन्ति। चित्रं चित्रे चित्राणि। तानि सुन्दराणि चित्राणि सन्ति।
सम्यक् महिला सम्भाषणं कुर्वन्ति महिलाः सम्भाषणं कुर्वन्ति हा, एतत् एतत् एषा, एताः हा, एताः महिलाः सम्भाषणं कुर्वन्ति सम्यक् बालकाः क्रीडन्ति हा, क्रीडन्ति तत् क्रीडन्ति बालकः बालकाः तत् हा, बालकाः तत् सः ते तौ ते ते बालकाः क्रीडन्ति हा, बालिकाः कङ्कणानि कङ्कणानि क्रीडन्ति एतत् एतानि बालिकाः कङ्कणानि क्रीडन्ति सम्यक् उत्तमम् धन्यवादः अग्रे गच्छामः अधो लिखितानि वाक्यानि पुल्लिङ्गे परिवर्तय पुनः लिखत् उच्चैः पठत च स्त्रीलिङ्गे वाक्यं दत्तमस्ति तस्य परिवर्तनं पुल्लिङ्गे कुर्मः यथा एषा पठति एषा तस्य स्थाने एषः आगच्छति पठति पठति एव समानेव क्रियापदं तत्र परिवर्तनं नास्ति अनन्तरं तनिषः वदति वा इदानीं पञ्चवाक्यानि वदतु चतुर्दशवाक्यानि सन्ति पञ्चवाक्यानि तनिषः परिवर्तनं करोति पञ्चपलोमि पञ्चपावकी एताः बालिकाः गच्छन्ति पुल्लिङ्गे परिवर्तनं करोतु तनिष् तनिषः आम् एताः बालिकाः गच्छन्ति परिवर्तनं करोतु पुल्लिङ्गे एता बालिका गच्छन्ति गच्छति पुल्लिङ्गे एते बालकाः गच्छन्ति सम्यक् एतां छात्रां पश्यामि एतां छात्रां पश्यामि एते छात्रे पश्यतः पुल्लिङ्गे एतं छात्रः छात्रं एतं छात्रं पश्यामि पश्यामि। समानेव भवति न अग्रे छात्राः एतासु विश्वासं न कुर्वन्ति छात्रः तस्य स्थाने किम् आगच्छति छात्राः एव छात्रः वचनं छात्रा पुल्लिङ्गे स्त्रीलिङ्गे समानम् एतासु तस्य किम् आगच्छति एतासु एतेषु एतासु स्त्रीलिङ्गे भवति एतेषु छात्राः एतेषु विश्वासं न कुर्वन्ति एतया किं भवति एतया स्त्रीलिङ्गे तृतीया विभक्ति एकवचने अस्ति रूपम् तो पुल्लिङ्गे किं भवति एते पुल्लिङ्गे एतया पुल्लिङ्गे किं भवति तस्य रामः चिन्तयतु रामः रामौ रामाः रामं रामौ रामान् तृतीया एकवचनरूपं किम् आगच्छति रामेण रामः एतया स्त्रीलिङ्गे अस्ति तस्य पुल्लिङ्गे रूपं किं भवति एतेन रामेण वत् एतेन रामेण एतेन किं भवति पूर्णवाक्यं वदतु अग्रे एतेन किं भवति एतेन किं भवति एते बालिके पश्यामि एते बालके पश्यामि पुल्लिङ्गे एते द्विवचने आगच्छति एषा एते एताः पुल्लिङ्गे समानरूपं किं भवति एषः एतौ एते एतौ एतौ बालके पश्यामि बालिके आगच्छति वा बालके बालकः द्विवचनरूपं किं भवति बालकं द्वितीया विभक्ति न द्विवचने विभक्ति समानेव भवति खलु एतौ बालकान् बालकौ रामः रामौ रामाः बालिका बालिके बालिकाः लता लते लताः द्विवचने किम् आगच्छति बालकौ पश्यामि एतौ बालकौ पश्यामि सम्यक् अग्रे गच्छामः पलोमि पञ्चवाक्यानि परिवर्तनं करोतु एतयोः गृहम् अस्ति एतयोः गृहम् अस्ति एतयोः कदा आगच्छति एतयोः एव भवति द्विवचने स्त्रीलिङ्गे अपि पुल्लिङ्गे अपि
खलु? एतयोः हेतोः एव भवति, एतयोः गृहमस्ति, तत्र परिवर्तनं न भवति खलु? एतयोः गृहमस्ति, समाने एव भवति। एताभ्यः जलं दास्यामि, एताभ्यः जलं दास्यामि। चतुर्थी विभक्ति बहुवचने आगच्छति न स्त्रीलिङ्गे, तस्य स्त्रीलिङ्गे एताभ्यः बहुवचने भवति, तस्य पुल्लिङ्गे किं भवति रूपं समानेव? एतेभ्यः, एतेभ्यः किं भविष्यति? अवगतम्? एतेभ्यः जलं दास्यामि, एतेभ्यः जलं दास्यामि। अग्रे एताभिः किं भविष्यति? एताभिः किं भविष्यति? एताभ्यः किं भविष्यति? एताभिः कदा आगच्छति? एतैः न तृतीया बहुवचने पुल्लिङ्गे, एताभिः पुल्लिङ्गे तृतीया विभक्तौ बहुवचनरूपं भवति, तस्य पुल्लिङ्ग समानरूपम् एतैः आगच्छति। एतैः किं भविष्यति? अवगतम्? एताभ्यां किं प्रयोजनम्? एताभ्याम् एव भवति, समानेव भवति, अपि स्त्रीलिङ्गे। एताभ्यां किं प्रयोजनम्? एतासां कार्यं पश्यामि, एतासु कार्यं, एतेषां कार्यं पश्यामि। सम्यक्, तदेव अहम् उक्तवती, पुस्तकं पार्श्वे पुरतः स्थापयतु, एकवारम् अवलोकनं कुर्वन्तु, एकवारं दृष्ट्वा आगच्छन्तु, अस्तु? अद्य गृहं गत्वा लिखतु पुस्तके उत्तराणि, अस्तु? अग्रे बावकी वदति वा? अहम् एतस्यै फलं यच्छामि। अहमेव भवति एतस्यै चतुर्थी एकवचनं, एतस्मै आगच्छति। अहम् एतस्मै फलं यच्छामि, अहम् एतस्मै फलं यच्छामि। अग्रे गच्छामः। त्वम् एते बालिके पश्य, त्वम् एतौ बालकौ पश्य, त्वम् एतयोः स्नेहं करोषि, समानेव एतयोः स्नेहं करोषि, समानरूपम्। एतयोः स्नेहं करोषि। अग्रे गच्छामः। त्वम् एताभ्यां किं ददासि? समानेव भवति, एताभ्याम् त्वम् एताभ्यां किं ददासि? त्वम् एताभ्यां किं ददासि? प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति मानवाः, तस्मात् प्रियं हि वक्तव्यं, वचने का दरिद्रता? काकः कृष्णः पिकः कृष्णः, को भेदः पिककाकयोः? वसन्तसमये प्राप्ते काकः पिकः। सुभाषितानि सन्ति। उपायेन सर्वं शक्यं, द्वितीया विभक्ति। अस्तु, अवन्तिका पठति वा? एकनिमिषम्। कश्चन महावृक्षः आसीत्, तत्र कश्चन काकः पत्न्याः सह वसति स्म। तस्य एव वृक्षस्य कोठरे कश्चन कृष्ण सर्पः अपि वसति स्म। भूतकालार्थे स्म एतस्य पदस्य प्रयोगं कुर्मः। तत्र कृष्णसर्पः तयोः शावकान् खादति। शावकान् इत्युक्ते शावकान् अस्ति, शिशुः अस्ति न, शावकान्, काकस्य शिशुः, लघुबालकः, शावकान्। एतेन शावकः शिशुः, काकस्य शिशुः शावकः, शावकान् द्वितीया विभक्ति बहुवचनं। कृष्णसर्पः एकमस्ति चेत् शावकं खादति, बहुवचनम् अस्ति चेत् शावकान् खादति।
अग्रे। एतेन काकः काकी च महद्दुःखम् अनुभवतः स्मः स्मः उपयोगं नास्ति तत्र। हा। अतः एकदा काकः स्वमित्रस्य शृगालस्य समीपं गत्वा उक्तवान्, भोः मित्र, सः कृष्णसर्पः कदाचित् मारणीयः, भवान् कमम् अपि उपायं सूचयतु इति। शृगालु एकम् उपायं सूचितवान्। उपायं श्रुत्वा काकः अतिसन्तुष्टः अभवत्। तदनन्तरं काकः उड्डयति आकाशे उड्डयति काकः। अवगतम्? उड्डयति। उड्डयनं कुर्वन् नगरम् आगतवान्। तत्र महाराजस्य प्रासादस्य सरोवरे अन्तः पुरस्त्रियः क्रीडायां मग्नाः आसन्। जलक्रीडा जानाति वा? तत्र किमस्ति, सरोवरः अस्ति खलु, सरोवरे ते तत्र तरन्ति, क्रीडां कुर्वन्ति। अवगतं? स्विमिङ्ग् पूल् अस्ति खलु, तदेव बृहत् सरोवरम् अस्ति। तस्मिन् सरोवरे ते क्रीडा कुर्वन्ति, क्रीडाः। तासां वस्त्राणि आभरणादि च सरोवरस्य सोपानेषु स्थापितानि आसन्। काकः तत्र गतवान् एकं स्वर्णहारं स्वीकृत्य अरण्याभिमुखं परिस्थितवान्। तत् सुवर्णहारं जानाति वा? हारमस्ति न, सुवर्णं जानाति? माला अस्ति वा? माला अस्ति। सुवर्णम् इत्युक्ते गोल्ड्। तस्य हारमस्ति। तो हारं मुखे स्वीकृत्य अरण्याभिमुखं, तस्य गृहम् अरण्ये अस्ति खलु, वने अस्ति खलु। तो वनं प्रति मुखं कृत्वा प्रस्थितवान्, गतवान्। तदृष्ट्वा राजभटाः काकम् अनुसृतवन्तः। राजभट्टाः राजसैनिकाः एतत् दृष्ट्वा काकः वनं प्रति गच्छति, तो ते अपि तस्य किमस्ति, तस्य पृष्ठतः गच्छन्ति, पृष्ठतः तस्य अनुसृतवन्तः वदामि न, अनुवदन्तु, इदानीम् अनुवदन्तु, फालो कुर्वन्तु, अनुसृतवन्तः फालो इति। काकः अरण्यम् आगत्य महावृक्षस्य कोठरे तं हारं पतितवान्। स्वयं दूरं गतवान् च। राजभटाः तत्र आगतवन्तः। कोठरे ते हारं दृष्टवन्तः। यदा ते तं हारं स्वीकर्तुम् उद्युक्तः, तदा तत्र स्थितः कृष्णसर्पः कोपेन बहिः आगतवान्। राजभटा दण्डप्रहरेण तं मारितवन्तः, हारं च नीतवन्तः। सत्यम् एवम् उपायेन हि सर्वं शक्यं। तदनन्तरं काकः पत्नी यः सुखेन जीवितवान्। अवगतं? पाठस्य अर्थम् अवगतं? कथाम् अवगतवन्तः? सर्पः आसीत्, कृष्णस्य तत्र वृक्षे काकः अस्ति, तस्य पत्नी अपि अस्ति, खादयति, तस्य शावकान् खादितवान्। तो महत् दुःखं ते अनुभूतवन्तः काकः काकी। तो किं कुर्मः एवं चिन्तितवन्तः। तस्य मित्रम् आसीत् श्रीगालस्य समीपे गतवन्तः। तो श्रीगालः एकम् उपायं दत्तवन्तः, एकम् उपायं सूचितवन्तः। उपायं श्रुत्वा काकः तस्य उपायनस्य पालनं कृतवन्तः। उड्डयनं कुर्वन् नगरं
गतवान् तस्य महाराजस्य प्रसादस्य तत्र किमस्ति महिलाः सन्ति ते जलक्रीडा कुर्वन्ति तो तेषां आभरणानि तत्र वस्त्राणि सन्ति तेषां तासाम् आभरणानि सन्ति ते तो किमस्ति काकः एकं सुवर्णहारं मुखे अपहृत्य वने मुखं कृत्वा प्रस्थितवान् वने गत्वा वृक्षे तत्र सर्पः आसीत् न तस्य किमस्ति कोठरे स्थापितवान् कृष्णः सर्पः बहिः आगतवान् सैनिकः तं सर्पं दृष्ट्वा दण्डप्रहारेण तं मारितवन्तः हारं स्वीकृतवन्तः किमस्ति सर्पस्य मृत्युः अपि भवति तो एवम् उपायं कृत्वा काकः सुखेन जीवितवान् पत्न्या सह सुखेन जीवितवान् अवगतम् अग्रे आद्या पठति अवधविका शब्दार्थः कश्चन कोई यानी शावकान शिशुओं को इन्फेंट्स कथनचित किसी प्रकार से एनी हाउ अग्रे किमस्ति आद्या न वदति वा न श्रूयते आद्या वदति वा नेट् कनेक्षन् सम्यक् नास्ति अवन्तिका भवती पठतु कश्चन कोई एनी शावकान् शिशुओं को इन्फेंट्स कथचित किसी प्रकार से एनी हाउ उड्डयनः उठता हुआ उगता हुआ फ्लाइंग अंतः पुरुषर्यः महल की महिलाएं वुमेन ऑफ पैलेस राजबड़ाः राजकीय सैनिक रॉयल सोल्जर्स अनुसृतवन्तः पीछा किया फॉलोड दैट अग्रे सावधेन पठतु एकवचनं द्विवचनं बहुवचनं अवन्तिका अध्यापिका अहं चिन्तयामि मम नेट् गच्छति इदानीं पठतु प्रथमपुरुष मध्यमपुरुष उत्तमपुरुष रूपाणि एकवचने द्विवचने बहुवचने करोति कुरुतः कुर्वन्ति करोषि कुरुतः कुरुत करोमि कुर्वः कुर्मः सम्यक् इदानीं अवन्तिका भवती पृष्टवती प्रथमपुरुषः का मध्यमपुरुषः का उत्तमपुरुषः का खलु बालकः करोति बालिका करोति बालिकः करोति बालकौ कुरुतः बालकाः कुर्वन्ति सः करोति सः तौ ते खलु सः करोति तौ कुरुतः ते कुर्वन्ति परन्तु मध्यमपुरुष किमस्ति कोऽपि अन्य अस्ति चेत् थर्ड पर्सन अस्ति चेत् करोति कुरुतः कुर्वन्ति इदानीं भवती वदतु भवती करोषि तो त्वं करोषि भवती पठति करोति अवन्तिका अद्यापि करोति भवत् कुरुतः त्वं युवां कुरुतः इदानीं यू ऑल डू भवती करोति अवन्तिका करोति पलोमी करोति पावके करोति कुरुथः त्वं युवां यूयम् इदानीम् अहं करोमि उत्तमपुरुष अहम् उत्तमपुरुष आई अहं करोमि मम पुत्रः करोति अहम् आवां कुर्वः अहं करोमि मम पुत्रः करोति भवती करोति आद्या करोति पलोमी करोति पावकी करोति वयं कुर्मः अवगतम् थर्ड पर्सन सेकेंड पर्सन फर्स्ट पर्सन आङ्ग्लभाषायां वदामः वयं पूर्वं पठितवन्तः खलु इदानीं स्पष्टमस्ति खलु
नहीं इतोपि अधिकम् अभ्यासं कुर्मः चेत् आगच्छति। अस्तु? आम् हा। इदानीं पलोमि पठति वा? उच्चैः पठत अवगच्छत च। अहं रमेशः। पठतु पलोमि। अहं रमेशः अहं प्रातः शीघ्रम् उत्तिष्ठामि दन्तवादनं करोमि उद्याने धावामि योगासनानि करोमि च ततः आगत्य वस्त्राणि क्षालायां स्नानं करोमि च स्नानतपरम् ईश्वरं स्मरामि रोटिकां खादामि दुग्धं पिबामि च ततः परं विद्यालयं गच्छामि पाठं पठामि उत्तरं लिखामि क्रीडामि च ततः मध्याह्ने गृहम् आगच्छामि भोजनं करोमि विश्रामं च करोमि सायङ्काले देवालयं गच्छामि देवं नमामि प्रसादं स्वीकरोमि च ततः गृहम् आगच्छामि गृहपाठान् लिखामि च ततः परं भोजनं करोमि फलानि खादामि दूरदर्शनं पश्यामि पत्रिकां पठामि च तदनन्तरं दुग्धं पिबामि दन्तधावनं करोमि श्लोकान् वदामि शयनं करोमि च। पावकी वदति वा इदानीं प्रश्नानुत्तरं? कृष्णसर्पः कान् खादति? कृष्णः कानः शावकान् खादति। सम्यक्? सः कुत्र वसति स्म? सः वृक्षस्य कोठरे वसति स्म। अस्तु, इदानीम् अत्रैव वयं इदानीमेव समापयामः। प्रश्नानान् उत्तराणि लिखित्वा आगच्छन्तु। अस्तु, वयं चर्चां कुर्मः। हितं मनोहारी च दुर्लभं वच सुभाषितानि सन्ति। वयं एकं सुभाषितं पठतु, वयं समापयामः। हा, पठतु। आद्या पठतु। आम् अध्यापिका। सर्वे भवन्तु सुखिनः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, कश्चित् दुःखभाग् भवेत्। अन्वयः अस्ति, तस्य पृथक् पृथक् कृत्वा पदानि सन्ति। सर्वे सुखिनः भवन्तु, सर्वे निरामयाः सन्तु, सर्वे भद्राणि पश्यन्तु, कश्चित् दुःखभाग् मा भवेत्। एकं क्रमेण वयं लिखामः वाक्यानि ये श्लोके सन्ति। तात्पर्यार्थः, तस्य अर्थं श्लोकस्य भवति जगति सर्वे जनाः सुखयुक्ताः भवन्तु, सर्वे रोगरहिताः भवन्तु, सर्वे मङ्गलं पश्यन्तु, कश्चिदपि दुःखयुक्तः न भवेत्। तनिषा एकं सुभाषितं पठति, अनन्तरं समापयामः। एकनिमिषम् अहं वदामि। हा, इदानीं पठतु। दशमं सुभाषितं पठतु। परोपकाराय फलन्ति वृक्षाः, परोपकाराय वहन्ति नद्यः, परोपकाराय दुहन्ति गावः, परोपकारार्थमिदं शरीरम्। अन्वयः, तात्पर्यार्थः पठतु। हा। अन्यः वृक्षाः परोपकाराय फलन्ति नद्यः, परोपकाराय वहन्ति गावः, परोपकाराय दुहन्ति इदं शरीरं परोपकारार्थम्। तात्पर्यार्थः, वृक्षाः अन्येषाम् उपकाराय फलन्ति नद्यः, अन्येषाम् उपकाराय प्रवहन्ति गावः, अन्येषाम् उपकाराय दुग्धं यच्छन्ति। इदम् अस्माकं शरीरम् अपि अन्येषाम् उपकाराय अस्ति। अस्तु, अद्य अत्रैव समापयामः। शान्तिमन्त्रं वदति वा? का वदति?